सिंहशैलनिवासाय सिंहसूकररूपिणे श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् यज्ञेशाय महेशाय सुरेशाय महात्मने श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् अक्षयायाप्रमेयाय निधये अक्षराय च श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् चन्दनाङ्कितगात्राय पोत्रिणे परमात्मने श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् श्री श्रीअक्षयतृतीयां निजरूपधराय च श्रीवराह नृसिंहाय सिंहाद्रिशाय मङ्गलम् यतीश्वरेणार्चिताय गतये सर्वसाक्षिणे श्रीवराह नृसिंहाय सिंहाद्रिशाय मङ्गलम् सप्तोत्तरशते यज्ञे स्वस्वरूपधराय च श्रीवराह नृसिंहाय सिंहाद्रिशाय मङ्गलम् विशाखाय सुशाखाय सागराय अचलाय च श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गळम् श्रीभूनीलासमेताय भक्तानां कामधेन वे श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गळम् यज्ञाय यज्ञरूपाय यज्ञे यज्ञसाक्षिणे श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् पद्मनाभाय देवाय पद्मगर्भाय पद्मिने श्रीवराह नृसिंहाय सिंहाद्रीशाय मङ्गलम् मुक्कोर्नृसिंहदासेन सिंहाद्रीशस्य मङ्गलम् श्रीरङ्गयोगि कृपया प्रोक्तं सर्वार्थदायकम् इति श्रीमुक्कोरलक्ष्मी नृसिंहस्वामिना अनुगृहीतम् श्रीसिंहाचलवराह नृसिंहमङ्गलं सम्पूर्णम्